ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां ललजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां ललजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां ललजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां ललजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली महामायां त्रिनेत्रां बहुरूपिणीं
चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां ललजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां ललजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां ललजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां ललजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं
चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां ललजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां ललजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां ललजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां ललजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्
ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां ललजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां ललजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां ललजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां ललजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली नमो नमः।
ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां ललजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां ललजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां ललजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां ललजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं
चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्
ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली नमो नमः।
ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं
चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ महाकाली नमो नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्।